उच्यते अद्वेष्टा सर्वभूतानां मैत्रः करुणा एव च सन्तुष्टः सततं योगी यतात्मा निश्चयः यस्मान्नो विजिते लोको लोकान्नो विजिते च यः अनपेक्षा सुचिर्दक्ष उदासीनो गलभ्यतः यो न लिषति न द्वेष्टि न शोचति न काङ्क्षति समः शत्रौ च मित्रे च तथा मानापमानयोः तुल्यनिन्दा सुकृर्माणि सन्तुष्टो येन केनचित् हेतुरन्यामृतमिदं यथोक्तं पर्युपासते ओम जैसा श्रीमद् भगवद गीता सूत्र योग शास्त्र श्री समाधि भक्ति योग नाम द्वादश। ओम श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः। श्री भगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञमिति तद्विदः क्षेत्रज्ञं जाति मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यज्ञादिच्च यद्विकारी यतस्य यत् स च योग्यप्रभावश्च तत्समासेन निशृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रमयैश्चर्येतुमद्भिर्विनिश्चिते महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः इच्छाद्वेषार्थकं दुःखं सङ्घातस्य तनादिभिः एतच्चेत्रं समासेन सविकारमुदाहृतम् अमानित्वमदम्भित्वम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्रविनिग्रहः इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च जन्ममृत्युजराव्याधि दुःखदोषानुदर्शनम् असक्तिरनविश्वङ्गः बुद्धदारविहादिषु नित्यं सहस्रमर्जितत्वं निष्ठानिष्ठोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी निर्विकल्पेशसेवित्वामरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानानुदर्शनम् एतज्ज्ञानमिति प्रोक्तः ज्ञानं यततोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तं न समुच्यते सर्वतः पाणिपादं तत् सर्वतोक्षिष्णुमुखं सर्वतः श्रुतिमल्लोके सर्वमावृततिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृक्षैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानां जलं जलमेव च सूक्ष्मत्वात् तद्विज्ञेयं दूरस्थं चातिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितम् भूतभद्र च तज्ज्ञेयं ग्रसिष्णु प्रविष्णु च ज्योतिषामवितज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं विधि सर्वस्य विस्थितम् इति क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विद्याय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव वेदनानि भावनि विज्ञानाशानुग्रहस्यैव विद्धि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषं सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतस्थो हि मुक्ते प्रकृतिजान्गुणान् कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु उपदृष्टानुमत्ता च कर्ता भोक्ता महेश्वरः कर्मण्येति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च महिषः सर्वथा वर्तमानोऽपि न स भूयो विजायते ज्ञानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये ज्ञानन्दं श्रुत्वानेभ्य उपासते तेऽपि चावितरन्त्येव मृत्युश्रुतिपरायणः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञ संयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु
सर्वकरणेश्वरम् विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति समं पश्यति सर्वत्र समवस्थितमीश्वरम् नायस्यात्मनात्मानं ततो याति परां गतिम् प्रकृतेव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानं कर्तारं स पश्यति यदा भूतविदग्भावम् एकस्थलं पश्यति तदेव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वा निर्गुणत्वा परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वदं सौक्ष्म्याकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृष्णं लोकमिमं हृदि क्षेत्रं क्षेत्रे तथा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवामन्तरं ज्ञानचक्षुषा भूतप्रकृति मोक्षं च ये विदुर्यान्ति ते परम् ये विदुर्यान्ति ते परम् ॐ तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशः। ॐ श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूयो प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञातं मया सर्वे परां सिद्धितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यागतः सर्वेऽपि नोपजायन्ते प्रलयेनावसन्ति च मम योनिर्महद्ब्रह्मा तस्मिन् गर्भं ददाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति यः तासां ब्रह्ममहद्योनिरहं बीजप्रदापितः सत्त्वं रजस्तम इति गुणः